अथ पञ्चदशोऽध्यायः सूतौ वाच एवम् कृष्णसखः क्रिश्न कृष्णो भ्रात्राराज्ञा विकल्पितः नानाशङ्कास्पदम् रूपम् कृष्णविश्लेषकर्षितः शोकेन शुष्यद्वदन हृत्सरोजो हत प्रभः विभुम् तमेवानुध्यायन्नाशक्नोत् प्रतिभाषितुम् कृच्छ्रेण संस्तभ्यशुचः पाणिनामृज्यनेत्रयोः परोक्षेण समुन्नद्ध प्रणयौत्कण्ठ्यकातरः सख्यम् मैत्रीम् सौहृदम् च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह वाष्पगद्गदया गिरा अर्जुन उवाच वञ्चितोऽहम् महाराज हरिणा बन्धुरूपिणा येन मेऽपहृतम् तेजो देवविस्मापनम् महत् यस्य क्षणवियोगेन लोको य प्रियदर्शनः उक्तेन रहितोहेष मृतकः प्रोच्यते यथा यत्संश्रयाद्रुपदगेऽहमुपागतानाम् राज्ञाम् स्वयम्बरमुखे स्मरदुर्मदानाम् तेजो हृतम् खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्णा यत्सन्निधावहमुखाण्डवमग्नयेदामिन्द्रम् च सामरगणम् तरसा विजित्यो लब्धा सभामयकृताद्भुतशिल्पमाया दिग्भ्यो हरन् नृपतयो बलिमध्वरे ते तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्थे आर्योऽनुजस्तव गजायुत सत्त्ववीर्यः तेनाहिताः प्रमथनाथमखाय भूपा यन्मोचितास्तदनयन् बलिमध्वरे ते पत्न्यास्तवाधिमखक्लृप् षेक श्लाधिष्ठचारुकवरम् कितवैः सभायाम् स्पृष्टम् वितीर्यपदयोः पतिताश्रुमुख्या यस्तत् स्त्रियो विमुक्तकेशाः यो नो युगोपवनमेत्यदुरन्तकृच्छ्राद् दुर्बासोऽरि विहितादयुताग्रभुग्यः शाकान्निशिष्टमुपयुज्य यतस्त्रिलोकीम् सलिले सलिलविनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिशूलपाणिर्विस्मापितः स गिरिजोऽस्त्रमदान्निजं मे अन्येऽपि चाहममुनैव कलेवरेणा प्राप्तो महेन्द्रभवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मम् गाण्डीवलक्षणमरातिवधाय देवा सेन्द्राः श्रिता यदनुभावितमाजमीढ तेनाहमद्यमुषितः पुरुषेण भूम्ना यद्बान्धवः कुरुवलाब्धिमनन्तपारा मे को रथेन ततरेऽहमतार्यसत्वम् प्रत्याहृतम् बहुधनम् च मया परेषाम् तेजास्पदम् मणिमयम् च हृतम् शिरोभ्यः यो भीष्मकर्णगुरुशल्य च मूष्वदभ्रा राजन्यवर्यरथमण्डलमण्डितासु अग्रेचरो मम विभोरथयूथपाना मायुर्मनांसि च दृशा सह ओज आर्च्छत् यद्दोषु प्रणिहितं प्रणिहितम् गुरुभीष्मकर्णा नप्तृत्रिगर्तशलसैन्धववाल्लिकाद्यैः अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशुर्नृहरिदासमिवा सुराणि सौत्ये कुमतिनात्मद ईश्वरो मे मभवाय भजन्ति भव्याः माम् श्रान्तबाहमरयो रथिनो भुविष्ठन् न प्राहरन् यदनुभावनिरस्तचित्ताः नर्माण्युदाररुचिरः स्मितशोभितानि हे पार्थ हे अर्जुनसखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुर्लुठन्ति हृदयम् मम माधवस्य भोजनादि श्वैक्याद्वयस्य ऋतवानिति विप्रलब्धः सख्युः सखेव पितृवत्तनयस्य सर्वम् सेहे महान्महितया कुमते रघं ोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् रवलेन विनिर्जितोऽस्मि तद्वै धनुः शैशवः सरथो रथोहयास्ते सोऽहम् रथि नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूदसदीशरिक्तम् भस्मन्हुतम् कुहुकराद्धमिवोप्तमूष्या राजंस्त्वयाभिपृष्टानाम् सुहृदाम्नः सुहृत्पुरे विप्रशापविमूढानाम् निघ्नताम् मुष्टिभिर्मिथः बारुणीम् मदिराम् पीत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यम् चतुः पञ्चावशेषिताः ईश्वरस्य ईश्वरस्याविचेष्टितम् मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः जलौ जले यद्वन् महान्तोदन्त्यणीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मिथः एवम् बलिष्ठैर्यदुभिर्महद्भिरितरान्विभुः यदून्यदुभिरन्योन्यम् भूभारान्सञ्जहारः देशकालार्थयुक्तानि हृत्तापोपशमानि च हरन्ति स्मरतश्चित्तम् गोविन्दाभिहितानि मे सूतौ वाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहम् सौहार्दे शान्तासीद् विमला मतिः वासुदेवाङ्घ्र्यनुध्यान परिबृंहितरङ्घसा भक्त्या निर्मथिता शेषकषायधिषणोऽर्जुनः गीतम् भगवता ज्ञान यत्तत्सङ्ग्राममूर्धनि लकर्मतमोरुद्धम् पुनरध्यगमद्विभुः विशोको ब्रह्म सम्पत्या सञ्छिन्नद्वैतसंशयः लीनप्रकृतिनैर्गुण्या दलिङ्गत्वादसम्भवः निशम्य भगवन्मार्ग संस्थाम् यदुकुलस्य च स्वः पथाय मतिम् चक्रे निभृतात्मा युधिष्ठिरः पृथाप्यनुश्रित्य धनञ्जयोदितम् नाशम् यदूनाम् भगवद्गतिम् च ताम् एकान्तभक्त्या भगवत् त्यथोक्षजे निवेशितात्मो यया हरद्भुवो भारम् ताम् तनुम् विजहाभजः कण्टकम् कण्टकेनेव द्वयम् चापीषितुः समम् यथा मत्स्यादि रूपाणि धत्ते जैयादि अथ नटः भू भारः क्षपितो येन जहौ तच्छकले वरम् यदा मुकुंदो भगवानि मम मही जहौ स्वतन्वा श्रवणीयसत्कथा तदा हरेवाप्रतिबुद्धचेतसा मधर्महेतुः कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणम् बुधा पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभान्द्रित जिम् महिंसना गमनाय परियधा स्वराट पौत्रं बिनयना आत्मनः सुसमं गुणैः तोयनीभ्याह भूमे रब्ध शिंचद गजाउहजे मथुरायां तथा वज्रं शूरसेनपतिं ततः प्राजापत्यं निरूप्येष्टि मग्निनपि वदीश्वरः विश्रज्य तत्र तत् दुकूलवलयादिगम् निर्ममो निरहङ्कारः सञ्छिन्नाशेषबन्धनः वाचम् जुहावमनसि तत्प्राण इतरे च तम् मृत्यावपानम् सोत्सर्गम्

बद्धबाङ्मुक्तमूर्धजः दर्शयन्नात्मनो रूपम् जडोन्मत्तपिशाचवत् अनपेक्षमाणो निरगा दशृण्वन् बधिरो यथा उदीचीम् प्रविवेशाम् गतपूर्वाम् महात्मभिः हृदय ब्रह्म परम ध्यान नावर्ते तो यतो गतः सर्वे निर्जग्मुर भ्रातर कृत निश्चया कलिना धर्म मित्रेण दृष्ट स्पृष्टा प्रजा भुवि ते साधु यात््वात्यन्ति गमात्मनः मनसाधारया मासुर वैकुंठ चरणां परे तस्मिन्नारायण पदे एकांतमतयोगतिम् अवापुर्दुरवापाम् ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थाने विरजेनात्मनैव हि विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयम् ययौ द्रौपदी च तदाज्ञाय पतीनामनपेक्षताम् वासुदेवे भगवति एकान्तमतिरापतम् यः श्रद्धयैतद्भगवत्प्रियाणाम् पाण्डोः सुतानामिति सम्प्रयाणम् शृणोत्यलम् स्वस्त्ययनम् पवित्रम् लब्ध्वा हरौ भक्तिमुपैति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे पाण्डवस्वर्गारोहणम् नाम पंचदशोध्याय